अपराधा गजाननं भूतगणादिसेवितं कपित्तजम्बोफलचारुभक्षणाम् ओम पवित्रः पुत्रो वा सर्वावस्थान्तो विवाय स्मरेद पुण्डरीकाक्षिण्यवायाभ्यन्तरासुजीकीस्माय नमः स्वाहा नारायणाय नमः स्वाहा माधवाय नमः स्वाहा गोविंदे तु हस्तौ वृक्षाल्य ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापा शान्तिरुपदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वत्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीह ततो नो अभयं गुरो सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः हस्ते जलमादाय सङ्कल्पं कुर्यात् हरिः ओम्। ओम विष्णवे नमः।